हरि ओम 71st दशक यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेशी तु इष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा संप्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रुक्षैः नादैः समुद्वेजित सर्वलोकः भवद्विलोकावधिगोपवाटी प्रमध्य पापः पुनरापतत्वाम् तार्क्ष्यापि ताङ्ग्रेस्तव तार्क्ष्य एषः चिक्षेपवक्षो भुवि नाम पादम् भृगोपादघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य खुराञ्चलं द्राग् अमुञ्च चिक्षेपिथ दूरदूरं समूर्छितोऽपि हि अतिमूर्छितेन क्रोधोष्मणा खादितुमार्द्रुतस्त्वाम् त्वं वाहदण्डे कृतधीश्च बाहदण्डं न्याधास्तस्य मुखे तदानीं त्वद्रुद्धिरुद्धश्वसनो गतासुः सप्तिभवन्नप्यय ऐक्यमागात् आलम्भमात्रेण पशुसुराणां प्रसादके नूत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वं तुष्टुवुः केशवनामधेयम् कंसायते शौरिसुतत्वमुक्त्वा तं तद्वदोक्तं प्रतिरुध्यवाच प्राप्तेन केशि क्षपणावसाने श्रीनारदेन त्वम् अभीष्टुतो भूः कदापि गोप्यै सह काननान्ते निलायन क्रीडलोलुपं त्वां मयात्मजः प्राप दुरन्तमायो व्योमाभिधो व्योमचरोपरोधी सचोरपालायितवल्लवेषु चोरायितो गोपशिशुं पशुंश्च गुहासु कृत्वा पिदधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत् एवं विधैश्चाद्भुतकेलिभेदैः आनन्दमूर्छा मतुलां व्रजस्य पदे पदे नूतन यन्न सीमं परात्मरूपिन् पवनेशपायाः नारायणाखिलगुरो भगवन्नमस्ते।